राजोवाच यया गुप्तसहस्राक्षसवाहान् रिभुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकम् यथा तयिनशत्रून् येन गुप्तोमृधे श्रीशुक उवाच मृदः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माह तदिहैकमनाश्रुणो विश्वरूप उवाचिपाणिराजम्य था। स पवित्रौदङ्मुख कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यदशुचि नारायणमयं मर्म सन्नह्येद्भयमागदे पादयोर्जानुनोरुर्वोरुदरे हृद्यधोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेद् ॐ नमो नारायणायेदि विपर्ययमधापि वा करन्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादियकारन्दमङ्गुल्यङ्गुष्ठपर्वसु न्यसेतृदयोऽङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये नकारं शिखयादिशेद् वेकारं नेत्रयोर्युञ्ज्यान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुध स विसर्गं फटं दं दत् सर्वदिक्षु विनिर्दिशेद् ॐ विष्णवे नमैति आत्मानं परमं ध्यायेध्येयं षट्शक्तिभिर्युदं विद्या तेजस्तपोमूर्तिमिमं मन्द्रमुदाहरेद ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्त्याङ्घ्रिपद्मपदगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चापपाशाधानोष्टगुणोष्टबाहु जलेषु मां रक्षतु मत्स्यमूर्ति यादोगणेभ्यो वरुणस्य पाशाद् स्थलेषु मायावटुवामनो व्याद् त्रिविक्रमखेवतु विश्वरूप दुर्गेष्वडव्याजिमुखादिषुः प्रभु पायान्द्रसिंहोऽसुरयुधपारि विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतं गर्भा रक्षत्वसौमाध्वनियज्ञकल्पस्वदंष्ट्रयोन्नीदधरो वराह रामुद्रिकूडेष्वधविप्रवासे सलक्ष्मणो व्याद्भरताग्रजो माम् मामुग्रधर्मादखिलात्प्रमादाद् नारायणः पादु नरश्च हासाद् दत्तस्त्वयोगादधयोगनाथ पाह्याद् गुणेशकपिलकर्मबन्धाद् सनत्कुमारो वधुकामदेवाद् हयशीर्षा मां पथिदेवहेलनाद् देवर्षिवर्यः पुरुषार्चनान्तराद् कूर्मो हरिर् माम् विरयादशेषाद् तन्वन्दरिर्भगवान् पात्वपथ्याद् द्वन्द्वाद्भयादृषभो निर्जिदात्मा यज्ञश्च लोकादवताज्जनान्दाद् लोगणात्क्रोधवशादहीन्द्र द्वैपायनो भगवानप्रबोधाद् बुद्धस्तुपाखण्डगणात् प्रमादाद् कल्किकले कालमलात्प्रपाद धर्मा वनायुर्भृतावतारः मां केशोगदयाप्रातरव्याद गोविन्दासङ्गवमात्तवेणु नारायणप्राह्ण उदात्तशक्तिर्मत्यन्दिने विष्णुरीन्द्रपाणिः देवोपराह्णे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उदार्धरात्रे निशीथैको वधु पद्मनाभ श्रीवत्सथामा पररात्रैश्च प्रत्यूषैशोऽसिधरो जनार्दन दामोदरो व्यादनुसन्ध्यं प्रभादे विश्वेश्वरो भगवान् कालमूर्ति चक्रं युगान्दानलतिक्मनेमि भ्रमत्समन्दाद्भगवत्प्रयुक्तं भगवत्प्रयुक्तं दन्दक्ध्यरिसैन्यमाशु क्षं यथावादसखो हुदाश गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिण्डि निष्पिण्ड्यजिदप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णय चूर्णयारीन् त्वं यादुधानप्रमथप्रेतमादृपिशाच विप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरिदो भीमस्वनूरेर्हृदयानि कम्बयन् त्वं तिक्मधारासि वरारिसैन्यमीश मम चक्षुंषि चर्मतचन्द्रछादयद्विषामखोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केदुग्भ्यो नृभ्य एव च सरिसृवेभ्यो दंष्ट्रिभ्यो भूतेख्योऽम्भोऽभ्य एव च सर्वाण्येतानि भगवन्नामरूपास्त्रकीर्तनाद् प्रयान्दुसंक्षयं सद्यो येन श्रेयप्रदीपकाः गरुडो भगवान्स्तोत्रस्तोभश्चन्दोमयः प्रभुरक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेन स्वनामभि सर्वावद्भ्यो हरेर्नामरूपयानायुधानि न बुद्धीन्द्रियमनःप्राणान् पान्दुपार्षदभूषणाः यथा हि भगवानेव वस्तुदसदसच्च सत्यानानेन न सर्वे यान्तु नाशमुपद्रवा यथैकात्म्यानुभावानां विकल्पर्हितः स्वयं भूषणायुधलिङ्गाख्या ध मायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरि पादु स्वरूपैर्न सदा सर्वत्र सर्वग विदिक्षुदिक्षुर्थमधः समन्दादन्तर्बहिर्भगवान्नारसिंह प्रहापयं लोकभयं सुनेन सुतेजसाग्रस्तसमस्ततेजा मखवन्निदमाख्यातं वर्मनारायणात्मगं विजेष्यस्य सा येन दिंशिदोस्सुरयुधवान् एदद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा न कुतश्चिद्भयं तस्य विद्याम् धारयदो भवेत् राजदस्युग्रहादिभ्यो व्याख्रादिभ्यश्च कर्हिजित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विज योगधारणया स्वाङ्गम् जहो समरुधन्वनि तस्योपरि विमानेन गन्धर्वपदिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षया गगनान्यपतत्सद्य सविमानो चनादस्थीन्यादाय विस्मिद विस्मिदः स्नात्वा धामसुमन्वगाद् श्रीशुकवाच य या इदं शृणुयात्काले योद्धारयति चादृदः तं नमस्यन्ति भूतानि मुच्यते सर्वदो भयाद् एतं विद्यामधिगतो विश्वरूपाच्छदक्रदु त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य सुरान्